सर्वेभ्यः हार्दं स्वागतम्। अष्टाध्यायी कक्षार्थं मंगलेन आरभामहे। येनाक्षरसमां नादमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै वाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानदं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ माहेश्वराणि सूत्राणि अयिवुण ऋलृक् एवो अयौच हजबरट लण यमगणनम जभञ घढधष जबगडदश खफ छ ठ थ च टतव कपय शशसर हल इति माहेश्वराणि सूत्राणि। अथ चतुर्थोऽध्यायः। प्रथमः पादः। कल्याणी भगिनी अनुवदति वा? राम राम राम, श्रूयते वा? भवत्याः ध्वनिः न श्रूयते। राम राम राम, कल्याणी भगिनी, कीर्तना भगिनी श्रूयते वा? आम् श्रूयते। भवत्याः ध्वनिः श्रूयते, कल्याणी भगिन्याः न श्रूयते। कल्याणी भगिनी पुनः प्रयतताम्। न श्रूयते, तत्र कापि समस्या भवेत्। कृपया तत्र लॉग आउट कृत्वा पुनः लॉग इन भवतु। There might be some problem, or check the mic which you are using. If it doesn't solve the problem, then please log out and log in again. Okay. कीर्तना भगिनी अनुवदति वा? आम्। द्व्यचः इतश्चानिञः शुभ्रादिभ्यश्च विकर्णकुशीतकात् काश्यपे भ्रुवो वुक्च कल्याण्यादीनामिनम् कुलटाया वा चटकाया ऐरक गोधाया ढ्रक आरगुदीचाम् क्षुद्राभ्यो वा पितृष्वसुष्ठन् ढकिलोपः मातृष्वसुश्च चतुष्पाद्भ्यो ढङ्
चतुष्पाद्भ्योढं गृष्ट्यादिभ्यश्च गृष्ट्यादिभ्यश्च राजश्वशुराद्यत् राजश्वशुराद्यत् क्षत्राद्धः क्षत्राद्धः कुलात्खः कुलात्खः अपूर्वपदादन्यतरस्याञ्यड्ढकञौ अपूर्वपदादन्यतरस्याञ्यड्ढकयौ महाकुलादङ्खञौ दुष्कुलाढ्ढक दुष्कुलाढ्ढक स्वशुश्चः स्वसुश्चः भ्रातुर्व्यच्च भ्रातुर्व्यच्च व्यंसपत्ने व्यंसपत्ने रेवत्यादिभ्यष्ठक रेवत्यादिभ्यष्ठक गोत्रस्त्रियाः कुत्सनेन च गोत्रस्त्रियाः कुत्सनेन च वृद्धाष्ठक्सौ वीरेषु बहुलम् वृद्धाष्ठक्सौ वीरेषु बहुलम् धन्यवादाः कल्याणी भगिनी इदानीं प्रयत्नं क्रियताम् श्रूयते वा? आम् इदानीं श्रूयते भेश्च फाण्टाहृतिमिमताभ्यां नफिञौ फाण्टाहृतिमिमताभ्यां नफिञौ कुर्वादिभ्योऽन्यः सेनान्तलक्षणकारिभ्यश्च उदीचामिन् तिकादिभ्यः तिकादिभ्यः कौसल्यकार्मार्याभ्याञ्च अणोद्व्यचः उदीचां वृद्धादगोत्रात् वाकिनादीनां कुक्च पुत्रान्तादन्यतरस्याम् प्राचामवृद्धात्भिन्बहुलम्
मनोर्जाता वञ्यतौ शुक्च मनोर्जाता वैयतौ शुक्च मनोर्जाता वैयतौ शुक्च धन्यवादाः इदानीं ये पूर्वतनसूत्राणि वक्तुम् इच्छन्ति कृपया हस्तम् उपरि कुर्वन्तु those who like to recite the previous sutras please raise your hands Pragun Ram. I want to chant. तृतीयाध्यायस्य प्रथमः पादः from first. Can I start? आरभ्यताम् प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ सुप्पितौ गुप्तिच्किभ्यः सन् मान् बदतांशान्भ्यो दीर्घश्चाभ्यासस्य धातोः कर्मण समानकर्तृकादिच्छायां वा सुप आत्मनः क्यच काम्यच्च उपमानादाचारे कर्तुः किंसलोपश्च भृशादिभ्यो भुव्यच्वे सलोपश्च हलः लोहितादिराज्भ्यः क्यश् प्रगुण लोहिताद् वृषादिभ्यो वृषादिभ्यो भुव्यच्वेर्लोपश्च हलः लोहितादिराज्भ्यः क्यश् पुनः पूर्णं सूत्रं भृशादिभ्यो भुव्यच्वेर्लोपश्च हलः लोहितादिराज्भ्यः क्यश् कष्टाय क्रमणे कर्मणो रोमन्तथपोभ्यां वर्तिचरोः बाष्पोष्वभ्यामुध्वमने शब्दवैरकलः प्रकण्वमेघेभ्यः करणे सुखादिभ्यः कर्तृवेदनायां नमो वरिवश्चित्रङः क्यच पुच्छभाण्डचीवराण्णिङ् मुण्डमिश्रश्लक्ष्ललवणव्रत पुच्छभाण्डचीवराण्णिङ् निङ् नास्ति निङ् कखङ निङ् तावदेव निङ् गकारः मास्तु पुच्छभाण्डचीवराण्णिङ् पुच्छभाण्डचीवराण्णिङ् मुण्डमिश्रश्लक्ष्ललवणव्रतवस्त्र हलकलकृततुस्तेभ्यो णिच धातोरेकाचो हला धन्यवादाः सम्यक् सुमते सुब्रह्मण्यन् Sumati Subramanian, yourself muted. नमस्ते महोदय श्रूयते नमस्ते महोदय श्रूयते श्रूयते 3.2 40 to 60 महोदय आरभ्यताम् पू सर्वयोर्दारिसहोः सर्वकूलाभ्यकरीशेषु कषः मेघर्ति भयेषु क्रियः क्षेमप्रियमद्रेञ्च आशिते भुवः मेघर्ति पुनः वक्तुं शक्यते वा मेघर्ति भयेषु क्रियः तत्र भयेषु क्रियः इति मास्तु तत्र अवधानं मास्तु मध्ये मेघर्ति भयेषु क्रियः so don't give a pause मेघर्ति भयेषु क्रियः भयेषु क्रियः so don't stress this kakara that's it मेघर्ति भयेषु क्रियः मेघर्ति भयेषु क्रियः you're either giving a pause there or you're stressing that kakara don't do that so what you're telling is megharti bhayeshu kriyah is what you're telling
So it should be megharti bhayeshu kriyah. Bhayeshu kriyah. मेघर्ति भयेषु क्रियः. Okay, you need to practice a little bit, but don't give a pause or don't stress the letter ka. That's it. आं महोदय. क्षेमप्रियमद्रेञ्च आशिते भुवः कर्णभावयोः संज्ञायां भृतृवृजिधारिसहितपि दमः गमश्च अन्ताद्यन्ता. एकनिमिषं महोदय, एकनिमिषं. पुनः संज्ञायां भृतृवृजिधारिसहितपि दमः. अस्तु. गमश्च अन्ताद्यन्ताध्वदूरपार सर्वानन्तेषुडः आशिषिहनः अपेक्लेशतमसोः कुमारशीर्ष. Here you need to stress. अपेक्लेशतमसोः कुमारशीर्षयोर्निनिः लक्षणे जायापत्योष्टक अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघटाडघौ शिल्पिनी आढ्यसुभगस्थूलपलितनग्नान्ध प्रियेषु च्वर्तेष्वच्वौ क्रियकरणेक्षुन् कर्तरि भुवः खिष्णुच्छुकयौ स्पृशोनदकेक्विन् ऋत्विग्दधृक्स्रग्दिगुष्णिगञ्चुयुजिकृञ्चाञ्च यदादिषु दृशो नालोचने कैञ्च सत्सु द्विषद्रुहदुहयुजविदभिरच्छिदजिनी राजाम् उपसर्गेऽपि क्विप. महोदय एकः सन्देहः. तत्र कुमारशीर्षयोर्निः तत्र नकारद्वयस्यापि किमपि स्पष्टता श्रूयते किम्? भवत्या सम्यगेव उक्तम्. आं सम्यगेव उक्तं. तत्र नकारद्वयस्यापि तत्र भेदः दर्शितः. So you pronounced it properly. Ninihi. One for this first nakara, you need to roll your tongue a little bit. Na is just normal. Kumarashirshayornihi. Ninihi. You told it properly. So there is no mistake in that. So if you are not sure about it, you can just keep on hearing it and practicing it. That's it. But while you recited it, you told properly. धन्यवाद महोदय. धन्यवादः. सम्यक् उक्तम्. सूर्यनारायणन् महोदय. Namaste, sir. Namaste. I have to read 3.1.31 onwards, about 20 sutras. 3.1.1. Okay. 31 onwards. Ayadaya ardhatu va sanadhyanta dhatavah Sanadhyanta. There is no Mahaprana. Mahodaya. Sanadhyanta. No, there is no Sanadhyanta. Dhya is Alpa Prana. Sanadhyanta. Sanadhyanta. Sanadhyanta dhatavah. Dha is Mahaprana. Dhatavah. Syatasi lutoho shibbahulan loti kaspatayadhamamantre leti. Shamitam. Shibbahulan leti kaspatayadhamamantre liti ijadescha gurumatonruchaha dayayasascha ushavidajagrubyonyatarasyam bihri bruhuvam sluvaccha krui chanu pratyujyate liti vidam kurvan vyanyatarasyam abhyutsadayam prajanayam sikayan ramayamakah pavayam kriyad vidamakriniti chandasi Akranniti.
विदामक्रन्निति क्रन्निति क्षम्यतां क्रन्निति छन्दसि श्ली लुङि स्ले सिच् शलयिगुपधाद निट क्यसः क्षः अनेटः क्षः धनिट धाधनिट सः सः क्षः करेक्ट सर क्षः क्या शल सः इक्सः सः श्लिष you need to practice that, आलिङ्गने yes sir okay श्लिष आलिङ्गने न दृशः निःसृदृसृभ्यः कर्तरि चङ् विभाषा धेच् योः कुबेश्छन्दसि घुपेश्छन्दसि नोनयति ध्वनयत्यर्थयतिभ्यः अस्यतिवत्ति यातिभ्यो ख्यातिभ्यो ing it will end like this. ख्यातिभ्यो खादिभ्योऽङ् लिपि सिचि क्वश्च आत्मनेपदेष्वन्यतरस्यां पुषादिद्युदात् I need to practice sir I need to practice धन्यवाद from 41 itself you can tell the next time okay from within Gurvan okay sure धन्यवाद सम्यक् चित्रा त्यागराजन Can you hear me? sure Okay. I want to chant from third adhyaya, first pada 101 to 123. We'll start Can with I start? 121. Yes. Yeah. Avadya Panyavarya Garhya Panitavya Nirodheshu Vahyam Karanam Arya Swami Vaishyayoho Punah, can you repeat Aryaha? Arya Swami Vaishyayoho Upasarya Kalya Prajane Kalya Prajane Upasarja Kalya Prajane Upasarya Kalya Prajane Ajaryam Sangatam Vadasupikyapcha Bho Bhave Hanastacha Ejistu Sha Sridri Jushakyap. Is that what I said? Edistu Sha Sridri Jushakyap. Is my pronunciation okay? Pronunciation is good, but you need to practice it, telling it together. So how do I do it? Say that. Can you just Edistu Sha Sridri. Okay. Edistu Sha Sridri Jushakyap Ridupadacha Sridri Jushakyap Rudupadacha Klapichritehe Rudapadacha Klipichritehe Ichakkanah Bhyosanyam Ichakkanah Bhyosanyam. There is no Ichakkanah. Okay. Okay, fine. Ichakkanah Bhyosanyayam Vijer Vibhasha Rajasuya Surya Mrishodya Ruchya Kupya Krishna Pachya Vyatyaha Vidhyodjaunade Pushya Siddhyo Nakshatre Vipuya Niya Jitya Munja Kalkahalishu Pratyabhibhyam Grahesh Chandasi Padasvairi Bahvya Paksheshu cha Vibhasha Kribrishoh
युग्यं च पत्रे युग्यं Can you च repeat that again? युग्यं च पत्रे Yugyam. I will stop अमावास्यादन्यतरस्या there. या धन्यवादाः, सम्यक् उक्तम्। थैंक यू धन्यवादाः। अमित। राम राम महोदय। राम राम। प्रथमाध्याये प्रथमपादः 41। Did you tell 41? तृतीयाध्याये तृतीयपादः 41। Okay, sorry, I heard it as प्रथमाध्याय। तृतीयाध्याये तृतीयपाद और प्रथमपाद? प्रथमपादः। विदाङ्कुर्वन्त्वित्यन्यतरस्याम् अभ्युत्सादयां प्रजनयाञ्चिकयाम रमयामकः पावयां क्रियाद्विदामक्रन्नितिच्छन्दसि च्लिलुङि श्लेषिच सल इगुपधादनिक् सल इगुपधादनिटक्यश श्लिस् आलिङ्गने नदृशः पुनः शल इगुपधात् शल इगुपधादनिटक्यश अनिटक्सः क्षः अनिटक्सः yes श्लिस् आलिङ्गने नदृशः श्लिष आलिङ्गने yes सम्यक् अस्ति महोदय। आमाम् नदृशः निःसृदुसृभ्यः करतरिचं विभासाधेट्स्वोः गुपेच्छन्दसि नो नयति ध्वनयत्ते लयत्यर्दयितिभ्यः अस्य वक्तिख्यातिभ्योऽङ् लिपिसिचिफश्च अस्यति वक्तिख्यातिभ्योऽङ् लिपिसिचिफश्च आत्मनेपदेष्वन्यतरस्यां उषादिद्युताल्यदितः परस्मैपदेषु सर्तिसात्यर्तिभ्यश्च ईरितो वा ज्रीस्तम्भुं रुचुं लुचुग्लुचुग्लुञ्चुस्भ्यश्च क्रीम्रीद्रीरुहिभ्यश्छन्दसि चिणते पदः। Just a minute, it is not krimridr, it is krimridr ruhibhyachhandasi. क्रीम्रिद्रीरुहिभ्यश्छन्दसि not dri चिणते krimridr, it is not krimridri, it is krimridr रुहिभ्यश्छन्दसि चिणते पदः। दीपजनबुधपूरिताप्यायभ्योऽन्यतरस्यां। धन्यवाद महोदय। धन्यवादाः, सम्यक् उक्तम्। Okay, it's already time up, so we'll wind up the class here. Those who didn't get the chance, I will try to give a chance in the next week. धन्यवादाः। येनाक्षरसमां नादमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। सर्वेभ्यः नमस्काराः। अग्रिमकक्षायां पुनर्मिलामः।